व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागतीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने अथवा साम्प्रतं स्वरूपाणमेकशेषविभक्तौ सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने विचारः सञ्जातः यत् लिङ्गस्य परिहारः भवितुमर्हति, किन्तु वचन परिहारः न भवितुमर्हति आकृतिपक्षे इति विचारः भाष्यकारेण विहितः। अद्य भाष्यकारः तस्मिन् विषये अग्रे विचारयति। लिङ्गपरिहारश्चापि नोपपद्यते। लिङ्गपरिहारः अपि न भवितुमर्हति। फलतः यतोहि लिङ्गज्ञानमपि व्यक्तिपक्षे एव सम्भवति सम्यक्तया, जातिपक्षे सम्भवं नास्ति। अत्र किं प्रमाणं? तद् विशेषणानां चाजाते इति सूत्रस्य व्याख्याने भवन्तः सर्वेपि श्रुतवन्तः सन्ति। तस्य सूत्रस्य व्याख्यानं तत्र भगवान् भाष्यकारः लिखति, आविष्टलिङ्गा जातिः यल्लिङ्गम् उपादाय प्रवर्तते उत्पत्ति प्रवृत्त्या विनाशात् तल्लिङ्गं न जहाति। अर्थात लिंग व्यवस्था जाति पक्षेपि संभव। अतः लिंग व्यवस्था नयनाय या लिंग व्यवस्था स्थापनाय तत्र जाति पक्षस्य आवश्यकता न वर्तते। यथा जाति पक्षे यथा द्रव्य पक्षे अर्थात व्यक्ति पक्षे लिंगस्य व्यवस्थानं वर्तते तथैव जाति पक्षे अपि वर्तते। अतः भाष्यकारः तत्र लिखति आविष्टलिङ्गा जातिः, अर्थात लिंगे तत्र स्थित्वा जातिः तत्तल्लिंग विशिष्टमेव स्वकीयं स्वरूपं स्थापयति। यल्लिंग उपादाय प्रवर्तते उत्पत्ति प्रवृत्त्या विनाशात् अविनाशात् तत्तल्लिंगं न जहाति। अत्र तात्पर्यं किम् एतस्य वर्तते? अर्थात एकम् एव आश्रयगतं लिंगम उपादाय सर्वदा जातिः प्रवर्तते। यतो जातिः न कदाचित् निराश्रया तिष्ठति। जातेर्ज्ञानमपि तदाश्रयत्वेन व्यक्त्यैव भवति। अतएव अत्र लिखितम् आविष्टलिङ्गा जातिः। तत्र आविष्टलिङ्गा जातिः एतत्स्वरूपं कथं भवितुमर्हति? यतोहि अत्र लिखितम् अस्ति आविष्टलिङ्गा जातिः यल्लिङ्गम् उपादाय प्रवर्तते उत्पत्ति प्रवृत्त्या विनाशात् तल्लिङ्गं न जहाति। जातेरुत्पत्तिर्न भवति, जातिर्नाशः न भवति। नित्यत्वे सते अनेक समवेतत्वं जातित्वम् इति जातेर्लक्षणं वर्तते। तर्हि अत्र
आविष्टलिंगा जाति यल्लिंगम उपादाय प्रवर्तते उत्पत्ति प्रवृत्त्या अविनाशा तल्लिंगम न जहाति एतस्य कथनस्य किं तात्पर्यं भवति। यतोहि अनेन व्याख्यानेन इत्थं भवति यत् जातिरपि अनित्या वर्तते, यथा व्यक्तिः अनित्या भवति, किन्तु एवं नास्ति। जातिः सर्वदैव नित्यैव, अर्थात् तत्र एकम आश्रयगतम लिंगम उपादाय, आश्रयस्य सत्वा आश्रये तस्याः अवलोकनात् तदुत्पत्ति, आश्रयस्य नाशे सति तस्य अनुपलब्धिरेव अत्र नाशः। अर्थात व्यक्ति निष्ठा या उत्पत्ति यश्च विनाशः तस्य जातौ आरोप्य तथा व्यवहारात्र विहिता वर्तते। सिद्धान्ततया जातिः नित्या, न च तस्य उत्पत्तिः न च तस्य विनाशः। अतएव नित्यत्व यस्य उत्पत्तिर्भवति लोके तस्य नाशोऽपि भवति। एवं तत्र प्रागभावं तत्र विहाय, प्रागभावः तत्र नोत्पद्यते किन्तु नश्यते। एवं ध्वंसाभावः उत्पद्यते किन्तु न विनश्यते। अतएव अनादिः शान्तः प्रागभावः, सादिः अनन्तः ध्वंसभावः। किन्तु अन्येषां द्रव्यादीनां तत्र उत्पत्तिरपि भवति नाशोऽपि भवति। जातेः न चोत्पत्तिः न च विनाशः। आश्रयम् आश्रित्य, आश्रयः का भवति व्यक्ति, व्यक्तिमाश्रित्य जातिः प्रतीयते। व्यक्तेः नाशे सति जातेरप्रतीतिः। अतः आश्रयगतं लिंगम तत्र जातिः सर्वत्र गृह्णाति। यथा ग्राम्य पशु जातयः संघे स्त्रीत्वमेव तत्र गृह्णन्ति। यथा इमाः गावः, इमे गावः एवं रूपेण व्यवहारः भवति। एवमेव तत्र अन्यत्र तत्र पुंस्तुः प्रतीतिः भवति। यथा इमे ब्राह्मणाः, एवं स्वाश्रयनेक लिंग सत्तेपि स्वयं यत् किंचित एकमेव उपादत्ते, अतएव अनेक लिंगत्वादि सिद्धिर्भवति। उत्पत्ति प्रभृतिया अविनाशात् तल्लिंगम न जहाति। अतः लिंगस्य ज्ञानं जातिपक्षेपि संभवति कृत्वा तत्र जातिपक्षेपि लिंगस्य व्यवहारः भवितुमर्हति। अतः तत्र लिंगाश्रयणाय व्यक्तिपक्षः आवश्यकः इति कथनम् उचितं नास्ति। अतएव लिंगस्यापि परिहारः भवति। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिंगम् आस्थातुम् अवश्यं कश्चित् स्वकृतान्तः आस्तेय। लौकिकं लिंगम यादृशं प्रसिद्धं स्तनकेशवती स्त्री एवं रूपेण यः व्यवहारः वर्तते सः केवलं तत्र तत्तत् चेतन व्यक्तिषु एव उपलभ्यते। तल्लिंगम तत्र अचेतने वस्तुनि तत्र संभवं नास्ति। यदा अत्र यतो हि तात्पर्यम् इत्थं भवति यत् स्तनकेशवती स्त्री स्याल्लोमशः पुरुषः स्मृतः
उभयोरन्तरं यच्च तदभावे नपुंसकम् इति अवयव संस्थान विशेषात्मकं लौकिकं यल्लिंगं स्त्रियः पुरुषस्य च वर्तते तस्य ज्ञानं तावत् वृक्षादिषु न भवितुमर्हति। अपि च एषा लिंग व्यवस्था तत्र अर्थे भवति न तु शब्दे। अतः वैयाकरणानां तत्र प्रयोग विषयः शब्दः भवति, अपि तु सर्वेषामपि प्रयोग विषयः शब्दः। शब्देनैव सर्वं व्यवहारः सर्वेपि व्यवहारः तत्र सम्पद्यते। किन्तु तत्र शास्त्रदृष्ट्या विचारः वैयाकरणो विदधाति विचारं तत्र। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिंगम् आस्थातुम्। अतः शब्देषु तादृशस्य लौकिकस्य लिंगस्य अभावात् लौकिकं लिंगम् आस्थातुं वैयाकरणैः न शक्यं। तर्हि किं करणीयम्? अवश्यं कश्चित् स्वकृतान्तः आस्थेयः। तर्हि एतस्मिन् विषये अर्थात् लिंग ज्ञान विषये स्वकृतान्तः स्वसिद्धान्तः। अत्र कृत शब्दः सिद्ध शब्दः एतौ पर्यायवाचिनौ भवतः कृतान्तः सिद्धान्तः। तो कश्चित् स्वकृतान्तः स्वसिद्धान्तः आस्थेयः अर्थात् तस्य सिद्धान्तस्य स्थापना करणीया इत्यर्थः। तत्र प्रश्नः भवति कोऽसौ स्वकृतान्तः? कः स्वकृतान्तः भवति? भाष्यकारः वदति संस्त्यान प्रसवौ लिंगम्। संस्त्यान प्रसवौ लिंगम्। अत्र प्रश्नः भवति, अत्र संस्त्यान इति शब्देन प्रसव इति शब्देन किं गृह्यते? अर्थात् अनयोः शब्दयोः कः अर्थः? संस्त्यान प्रसवौ लिंगम् आस्थेयो इति उक्तं वर्तते भाष्यकृता, किन्तु किमिदं संस्त्यान प्रसवौ इति? अर्थात् संस्त्यान प्रसव शब्दयोः कोऽर्थः? वार्तिकं वर्तते संस्त्याने स्त्रायते डट् स्त्री सूते सप् प्रसवे पुमान् इति वार्तिकं वर्तते। किं तात्पर्यम्? अत्र संस्त्यानम् इत्यस्य स्त्यै संघी भवने इति धातुः। तस्मात् धातोः यदा भावे ड्रट् प्रत्ययः क्रियते स्त्यै ड्रट् टेः लोपेत स्तो रट् इति भवति। वर्णसम्मेलने स्त्रट् इति जायते टकारस्य तत्र इत्संज्ञायां जातायां स्त्रीत्वविवक्षां टिड्ढाणि सूत्रेण गीप् सति स्त्री शब्दः निष्पद्यते। अत्र भावे प्रत्ययसत्वात् अत्र संस्त्यानम् इति तस्य अर्थः भवति। एवमेव तत्र समनं प्रसवः सूयते इति प्रसवः घय प्रत्ययान्तः प्रसव शब्दः। अत्रापि भावे अर्थे घय प्रत्ययः। तो यत्र संस्त्यानं भवति संघीभवनं भवति तत् स्त्री, यत्र च प्रसवः भवति स पुमान्। सूते इति पुमान्। अत्र सूय प्रसवे इति धातुः। शोङ् प्राणि प्रसवे। शु इत्यत्र सकारस्य अत्र पकारः भवति। अथ च अत्र प्रत्यये सति पुमान् इति शब्दः निष्पद्यते।
तो प्रसवे विधेय इति पुमान् शब्दः। एवमेव तत्र संस्थाने अविधेये स्त्री इति शब्दः। अत्र यत्र संस्थानं सा स्त्री, यत्र च प्रसवः सः पुमान्, एवं रूपेण भावे प्रत्ययं विधाय एतौ शब्दौ निष्पन्नौ भवतः तत्र एतेषां स्थितिः तत्र शब्दे भवति। अतएव प्रश्नः जायते, न च लोकेऽपि स्त्यायते रे स्त्रीसूतेश्च पुमान्। स्त्यायति संगी भवति गर्भः यस्यां सा स्त्री, अथवा स्त्यायेते संघी भूयेते शुप्रशोणिते गर्भे यस्या सा स्त्री। एवं सूते उत्पादयति पुत्रादीन् सः पुमान्। एवं रूपेण अत्र एनयोः स्त्री पुंस शब्दयोः प्रवृत्तिर्जायते। तत्र लोकेऽपि अनयोः प्रयोगः, अनयोः शब्दयोः प्रयोगः भवति। तर्हि कथं भवान् कथयति? तत्र स्वकृतान्तः स्थेयः। यदा स एव सिद्धान्तः लोकेऽपि वर्तते, शास्त्रे वर्तते, तथैव भिन्नस्य सिद्धान्तस्य कथनस्य का आवश्यकता इति प्रश्नः जायते। भाष्यकारः समाधानं विदधाति, अधिकरण साधना लोके स्त्री स्त्यायति यस्यां गर्भः। स्त्यायति संघी भवति, अर्थात सुप्रशोणित रूपेण गर्भः यत्र संघी भवति। यस्यां स्त्रियां सा स्त्री इति भवति। एवं तत्र कर्तृसाधनश्च पुमान्, सूते इति पुमान्। अत्र शुं प्राणि प्रसवे धातो डुम्सुन् प्रत्ययः, तेन पुमान् इति शब्दः भवति। अतः कर्तृसाधनश्च पुमान्, सूते इति पुमान्। इह अर्थात शब्दे यत्र स्त्री शब्दस्य प्रवृत्तिः पुंस शब्दस्य प्रवृत्तिः, तत्र उभयत्र भावे अर्थे प्रत्ययः। यह पुनः उभयं भाव साधनं स्त्यानं प्रवृत्तिश्च। स्त्यानम् इति स्त्री, प्रवृत्तिश्च नाम तत्र प्रसवः इति पुमान्। अत्र प्रश्नः भवति, भवतः कथनं वर्तते भावसाधनः अयं स्त्री शब्दः पुमान् शब्दश्च, तर्हि कस्य पुनः स्त्यानं स्त्री प्रवृत्तिर्वा पुमान् भवति? कस्य स्त्यानं यदा भवति तदा स्त्री भवति, कस्य प्रवृत्तिर्भवति तदा पुमान् भवति। अनयोः तत्र का स्थितिः? किंच अत्र उत्तरं स्यात्? उच्यते यत्र गुणानां यत्र स्त्यानं, गुणानां यत्र प्रवृत्तिः, तदा स्त्री शब्दस्य व्यवहारः भवति, पुंस शब्दस्य व्यवहारः भवति। केषां गुणानाम्? उच्यते शब्दस्पर्शरूपरसगन्धानां। शब्दस्पर्शरूप रस गंधानाम एतेषां गुणानां यत्र स्त्यानं प्रवृत्तिर्वा तत्र स्त्री शब्दस्य पुंस शब्दस्य च व्यवहारः भवति। सर्वाश्च पुनर्मूर्तय एवात्मिकाः संस्थान प्रसव गुणाः शब्दस्पर्शरूप गंधवत्यः। सर्वाश्च पुनः मूर्तयः एव, मूर्तरूपाः आत्मिकाः। आत्मिकाः आत्मनि भवा इति आत्मिकाः। संस्थान प्रसव गुणाः, संस्थान संबंधिना प्रसव संबंधिना गुणाः। केचते शब्दस्पर्श रूप रस गंधवत्यः। एते सर्वे भवन्ति। संस्थान
एतेषां तत्र निर्धारणं कथं स्यात्? अर्थात् यदा एते सर्वेपि गुणाः सर्वत्र स्युः तर्हि इयं स्त्री अयं पुमान् इदं नपुंसकम् इति व्यवहारः कथं सञ्जायेत इति प्रश्नः भवति। उच्यते यत्र अल्पीयांशाः गुणाः तत्र अवरतः त्रयः शब्दाः। त्रयः यत्र अल्पीयांशाः गुणाः भवन्ति तत्र त्रयः गुणाः भवन्ति। शब्दः, स्पर्शः, रूपम् इति। शब्दः तत्र विशिष्टः भवति, स्पर्शोऽपि कश्चन विशिष्टः भवति, रूपमपि किञ्चित् विशिष्टं भवति इति कृत्वा यत्र अल्पयांशः अत्र त्रयः गुणाः शब्दः, स्पर्शः, रूपम्। रसगन्धौ न सर्वत्र भवति। प्रवृत्ति खल्वपि नित्या। प्रवृत्तिः खल्वपि तत्र नित्या भवति। कथं नित्या भवति? न हि इदं कश्चिदपि स्वस्मिन् आत्मनि मुहूर्तम् अपि अवतिष्ठति। कोऽपि जनः प्रतिक्षणं तत्र भिन्नं भिन्नं भवति, भिन्नो भिन्नो भवति। अतएव शीर्यते जीर्यते इति शरीरम्। प्रथम क्षणे यत् शरीरं द्वितीय क्षणे तत् शरीरं भिन्नं भवति। कथं? तत्र षड्विकाराः भवन्ति शरीरस्य। उत्पद्यते, अवतिष्ठते, वर्धते एवं रूपेण तत्र वर्तन्ते। भाष्यकारः कथयति न हि इदानीं कश्चिदपि स्वस्मिन् आत्मनि मुहूर्तम् अपि अवतिष्ठते। अर्थात् स्थायित्वेन कश्चन मुहूर्तमपि न अवतिष्ठते। वर्धते, यावदनेन वर्धितव्यं तावत् अपचयेन वा युज्यते। तो एवं यत्र एतेषां गुणानां तत्र वर्धनं भवति, स्थितिर् तत्र वर्धनं भवति, तत्र पुमान् इति व्यवहारः। यत्र च अपचयः भवति तत् स्त्री इति व्यवहारः। यत्र च उभयं भवति तत्र नपुंसकम् इति व्यवहारः। अतएव लिखितम् अत्र तच्चोभयं सर्वत्र। अर्थात एतेषां वृद्धि अपचय रूपाणां गुणानां स्थितिः सर्वत्र सर्वस्मिन्नपि पदार्थे भवति। अवस्थानं भवति, वर्धनमपि भवति, अपचयोऽपि भवति। अपचयः वर्धनं सर्वत्र जायते। सर्वत्र वर्धनमपि वर्तते, सर्वत्र अपचयोऽपि वर्तते। अतएव उभयम् इत्युक्तं वर्तते। वृद्ध्यपचय रूपम, वृद्धि उपचय, ह्रासः अपचय, तो वृद्ध्यपचय रूपम उभयं सर्वत्र भवति। यद्युभयं सर्वत्र कुतो व्यवस्था? यदा वृद्धिः अर्थात उपचयः अपचयस्य यदा सर्वत्र भवति सदैव वर्त भवति, तर्हि एतेषां गुणानां सत्त्वादपि तत्र व्यवस्था कथं भवितुमर्हति? यत् इयं स्त्री अयं च पुमान् इदं च नपुंसकम् इति व्यवहारः कथम् आगच्छेत्? उच्यते विवक्षातः। वक्तुः इच्छाधीनम् एतत् सर्वं भवति। संस्त्यान विवक्षायां स्त्री, प्रसव विवक्षायां पुमान्, उभयोरपि अविवक्षायां नपुंसकम्। यदा संस्त्यान कथनस्य विवक्षा भवति तदा स्त्री शब्दः भवति। यदा प्रसव विवक्षा भवति तदा पुमान् इति शब्दस्य व्यवहारः भवति। यदा उभयोः अविवक्षा भवति तदा नपुंसकम्। अतएव
यत्र कालभेदेन त्रयाणामपि विवक्षा भवति। यदा कश्चन शब्दः त्रिलिङ्गकः भवति, यदा ये विशेषणवाचिनः शब्द यथा शुक्लः, तो शुक्लः पुरुषः, शुक्ला शाटी, शुक्लं वस्त्रम्। अत्र शुक्ल शब्दः गुणवाची, फलतः आश्रय निष्ठं यल्लिङ्गं तस्य अत्र आरोपेण त्रिलिङ्गत्वं जायते। एवं केचन शब्दाः यथा तटः तटी तटम् इति शब्दः पुल्लिङ्गो भवति, स्त्रीलिङ्गो भवति, नपुंसकलिङ्गो भवति। एक कालावच्छेदेन त्रिलिङ्गकस्य प्रयोग विषयता न वर्तते, भिन्न कालावच्छेदेन भवति। कदाचित् तटशब्दः पुल्लिङ्गः, कदाचित् स्त्रीलिङ्गः, कदाचित् नपुंसकलिङ्गः। एवमेव यस्य शब्दस्य लिङ्गद्वयं तत्रापि कालभेदेन तत्र भिन्ना भिन्ना व्यवस्था भवति। अयमपि विचारः स्त्रियाम् इत्यादि सूत्रे समागतः। एवमेव यश्च शब्दः नित्यपुल्लिङ्गः, नित्यस्त्रीलिङ्गः, नित्यनपुंसकलिङ्गः, तत्र एतेषां विवक्षा नित्यैव भवति। अतएव उक्तं विवक्षातः संस्थान विवक्षायां स्त्री, यत्र नित्या संस्थान विवक्षा भवति तत्र स्त्री एव व्यवहारः भवति। यदा रमा इति व्यवहारः। एवं जलवाची शब्दः अपशब्दः, एवं स्त्रीवाची शब्दः दारशब्दः नित्य पुल्लिङ्गः भवति। प्रसव विवक्षायां पुमान् नित्य पुमान् भवति। उभयोः अविवक्षां यदा उभयोः विवक्षा न भवति तदा ज्ञान इति शब्दः, वस्तु इति शब्दः, तत्र नित्यं नपुंसकलिङ्गत्वं भवति। एवं कश्चन सिद्धान्तः स्थापितः। अत्र भाष्यकारः पूर्वप्रश्नं स्मारयति। लिङ्गवचनसिद्धिः गुणविवक्षा अनित्यत्वात्। यतो हि गुणविवक्षा अनित्या वर्तते, अतः लिङ्गस्यापि सिद्धिर्भवितुमर्हति, वचनस्यापि सिद्धिः भवति। फलतः अत्र लिङ्गपरिहारः तु उत्पद्यते, किन्तु वचनपरिहारस्य ज्ञानं न भवितुमर्हति। लिङ्गवचनसिद्धिर्गुणविवक्षा नित्यत्वात् इति विचारात् लिङ्गपरिहारः भवितुमर्हति, वचनपरिहारस्तु नोपपद्यते इति भाष्यकारः पुनः स्मारयति पूर्वं वाक्यम्। भाष्यकारः कथयति भवतु न भवतः यः पूर्वः प्रश्नः तस्य उत्तरम् अधुना दातुं शक्यते। वचनपरिहारश्चापि उत्पन्नः, वचनपरिहारो भवितुमर्हति। कथम्? तत्र जातिव्यक्त्योः अभेदव्यवहारस्य जागरूकत्वात्। इदं तावत् अयं प्रष्टव्यः। यह जातिवादी सो प्रष्टव्यः, यश्च व्यक्तिवाची सो प्रष्टव्यः। अथ यस्य द्रव्यं पदार्थः कथं तस्य एक वचन द्विवचन बहुवचनानि भवन्ति। अर्थात यह व्यक्ति पदार्थवादी वर्तते, व्यक्ति पदार्थवादी, सः एक वचनं शब्दे कथं नियमयति, द्विवचनं कथं नियमते, बहुवचनं कथं नियमते। तदा उच्यते एवं सवक्षति एकस्मिन् एकवचनं द्वयोर् द्विवचनं बहुषु बहुवचनं। अर्थात एकत्व विवक्षायाम् एकवचनं भवति, बहुत्व विवक्षायां द्वित्व विवक्षायां द्विवचनं भवति, बहुत्व विवक्षायां बहुवचनं भवति। यदि तस्यापि वाचनिकानि न स्वाभाविकानि, अर्थात विवक्षाधीनमेव एक वचन द्विवचन बहुवचन प्रयोगो भवितुमर्हति। विवक्षाधीनो भवति अयं प्रयोगः। स्वाभाविकः अयम् एकवचनः द्विवचनः बहुवचनः शब्दः इति न वक्तुं शक्यः। तर्हि
पक्षौ अपि तथा पक्षेपि तथा संभवम् एवं अहमपि एवं वक्ष्यामि। अर्थात जातिवादी कथयति अहमपि एवं वक्ष्यामि। एकस्मिन् एकवचनं द्वयोः द्विवचनं बहुषु बहुवचनं। जाति पक्षेपि तत्र एकत्वविवक्षायाम् एकवचनं भवति, द्वितीयविवक्षायां द्विवचनं भवति, बहुतविवक्षायां बहुवचनं भवति। तर्हि कथम् एतत् सम्भवं भवति? यः व्यक्तिपक्षं मन्यते सोऽपि अवच्छेदकतया जातिं स्वीकरोति। जातिविशिष्टमेव द्रव्यं भवति। यश्च जातिवादी सोऽपि आश्रयतया द्रव्यं स्वीकरोति, व्यक्तिं स्वीकरोति। तदाश्रयतया एकत्र जातिः अवच्छेदकतया स्वीक्रियते। एकत्र पक्षे व्यक्तिः अवच्छिन्नत्वेन स्वीक्रियते, आश्रयत्वेन स्वीक्रियते। जात्यवच्छिन्ना व्यक्तिः भवति। अदेव भाष्यकारः कथयति न हि आकृति पदार्थकस्य द्रव्यं न पदार्थः, द्रव्यपदार्थस्य का वा आकृतिर्न पदार्थः। अर्थात यह जातिवादी भवति सोऽपि आश्रयतया द्रव्यं स्वीकरोत्येव। यश्च व्यक्तिवादी भवति सोऽपि अवच्छेदकतया जातिं स्वीकरोत्येव। अतः जातिः पदार्थः व्यक्तिः अपि पदार्थः। एवं नास्ति ये जातिरेव पदार्थः अथवा व्यक्तिरेव पदार्थः, अपितु उभयोः उभयं पदार्थः। जातिवादिनः अपि उभयं पदार्थः, व्यक्तिवादिनः अपि उभयं पदार्थः। तत्र भेदः कः? कस्यचित् किंचित् प्रधानभूतं किंचित् गुणभूतं। यः आकृतिं पदार्थं मन्यते सः तत्र प्रथमोपस्थितत्वात् जातिं पदार्थं मत्वा आक्षेपेण व्यक्तेः ज्ञानं करोति। फलतः तत्र प्रधानभूतं तत्र जातिः भवति। तत्र आक्षेपेण व्यक्तेः ज्ञानात् तत्र गुणभूतत्वं व्यक्तेर्भवति। एवं यः तत्र द्रव्यं पदार्थः इति यस्य पक्षः तत्र प्रधानभूतं द्रव्यं भवति। गुणभूता तत्र जातिः भवति। एवं आकृति पदार्थस्य आकृतिः प्रधानभूतः द्रव्यं गुणभूतं, द्रव्य पदार्थस्य द्रव्यं प्रधानभूतं आकृतिर्गुणभूता। केवलं प्रधान विषये भेदः। आकृतिवादी द्रव्यं तत्र गुणभूतत्वेन स्वीकरोति, द्रव्यवादी आकृतिं गुणभूतत्वेन स्वीकरोति। अयमेव भेदः। पदार्थौ तत्र पदार्थत्वेन आकृति व्यक्ति उभाभ्याम् अपि स्वीकृते भवतः इति विचारः सञ्जातः। अधुना भाष्यकारः कथयति गुणवचनाद्वा लिंगवचनानि भविष्यन्ति। गुणवचनात् विशेषणवाच्यत्वात्। आकृतिः विशेषणं, लिंगमपि विशेषणं, संख्या अपि विशेषणत्वेन उक्तः। यथा एकः पुरुषः, शुक्लः पुरुषः एवं रूपेण। गुणवचनाद्वा लिंगवचनानि भविष्यन्ति। तद्यथा गुणवचनानां शब्दानां
आश्रयतः लिंगवचनानि भवन्ति। अर्थात यस्य आश्रयः यथा तद्रूपेण गुणभूताः शब्दाः अपि तल्लिंगकाः तद्वचनकाः भवन्ति। यथा शुक्लं वस्त्रम्, अत्र वस्त्र शब्दः तत्र विशेष्यभूतः नपुंसकलिंगः एकत्ववाची च वर्तते। तर्हि तद्विशेषणं शुक्ल शब्द विशेषणं शुक्ल इति शब्दः नपुंसकलिंगम् एकवचनं च प्रयुज्यते, शुक्लं वस्त्रम् एव रूपे। एवमेव शाटी इति द्रव्यं, शाटी इति शब्दः नित्यस्त्रीलिंगः। फलतः तस्य विशेषणं यः शुक्ल शब्दः सोऽपि स्त्रीलिंगः भवति, शुक्लः शाटी। एवं कम्बल शब्दः नित्यपुल्लिंगः, तस्य विशेषणत्वेन प्रयुक्तः शुक्ल शब्दः सोऽपि पुल्लिंगः एकवचनश्च भवति, शुक्लः कम्बलः। एवं शुक्लौ कम्बलौ अत्र द्वित्वस्य विवक्षा, शुक्लाः कम्बलाः इति तत्र बहुत्वस्य विवक्षा। तो एवं यल्लिंगकं यद्वचनकं विशेष्यं तल्लिंगकं तद्वचनकं विशेषणम् अप्रधानभूतं भूतः यः शब्दः सः आश्रयगते लिंगवचने तत्र आश्रयते। यदशौ द्रव्यं श्रितो भवति गुणः तस्य यल्लिंगं वचनं तद्गुणस्यापि भवति इति भाष्यकारः स्वयं वदति। यद असौ गुणः द्रव्यं श्रितो, अर्थात यद द्रव्यं श्रितः गुणः भवति तस्य द्रव्यस्य यल्लिंगं यच्च वचनं तद्गुणस्यापि भवति। एवं इहापि अत्रापि यदसौ द्रव्यं श्रिता आकृति, या तत्र आकृति यं द्रव्यं श्रिता तिष्ठति तस्य द्रव्यस्य यल्लिंगं यद्वचनं तद् आकृतेरपि भवति। अतः व्यक्ति पक्षेपि स्वरूपाणाम् एकशेषे विभक्ति सूत्रस्य आवश्यकता वर्तते, जाति पक्षेपि एतस्य सूत्रस्य आवश्यकता वर्तते। उभय पक्षेपि यतोहि तत्र अतएव भाष्यकारः अत्र समाददाति। एवं विहापि यदसौ द्रव्यं श्रिता आकृतिः तस्य यल्लिंगं वचनं च तद् आकृतेरपि भवति। अग्रे कथं जायते अयं व्यवहारः तत्र प्रश्नः जायते। तो जाति जात्राश्रययोः अभेद उपचारात् अभेदस्य अध्यवसायात् निश्चयः भवति। अनयोः जाति व्यक्त्योरभेदः द्रव्यात्मा जातिः इति व्यवहारः भवति। जाति तद्वतोः अभेदस्य निश्चयत्वम्। प्रतीयमाना तल्लिंग संख्यादिग्राहिणी च जाति भवति। अतः जाति पक्षेपि एतत्सूत्रस्य आवश्यकता भवति। अग्रे वार्तिककारः कथयति अधिकरणगतिः साहचर्या आकृतौ आरम्भाणादीनां संभवः नास्ति इति कृत्वा आकृति सहचरिते द्रव्ये आरम्भमाणादीनि भविष्यन्ति। यथा पूर्वम् अस्माभिरुक्तमासीत् यत् नित्यत्वे सति अनेक संवेतत्वं जातित्वं जातिर्लक्षणम्। यस्य पदार्थः नित्यः भवति तस्य न च उत्पत्तिः न च विनाशः। आद्यन्तरहितत्वमेव नित्यत्वम्। यस्य आदिरपि नास्ति अन्तोऽपि नास्ति। तो जातिः तथैव। जातेः आरम्भः न भवति, जातेरुत्पत्तिर्न भवति, अतएव जातिर्विनाशोऽपि न भवति। अतएव भाष्यकारः कथयति आकृतौ आरम्भणादीनाम् आरम्भणं विनाशः
आदिपदेन विनाशस्य ग्रहणम् आकृतौ आरम्भणादीनां सम्भवः नास्ति। कथं सम्भवः नास्ति? नित्यत्वात्। तर्हि तत्र कथं ज्ञानं स्यात्? आकृतिसहिचरितं यद् द्रव्यं तस्य आरम्भणम् भवति विनाशोऽपि भवति। तर्हि आकृतिसहिचर्ये द्रव्ये आरम्भणादीनि भवन्ति। यस्मिन् क्षणे वयं ताम् आकृतिं पश्यामः द्रव्याश्रितत्वेन तदा अयं भावः हृदि भवति यत् एतस्य उत्पत्तिर्जाता। उत्पत्तिर्न भवति जाते अपि तु आविर्भावो भवति द्रव्य। यदा द्रव्यस्य उत्पत्तिः तन्निष्ठतया जातेरपि प्रतीतिर्भवति आविर्भावात् तस्य। एवमेव यदा द्रव्यस्य नाशः तन्निष्ठः जातेः तत्र तिरोभावो भवति। एतस्य अन्यत्रापि भाष्ये विचारः सञ्जातः वर्तते। यदा तत्र स्वर्णद्रव्यो भवति, द्रव्यं भवति, कदाचित् तस्य कुण्डलानि क्रियन्ते, कदाचित् तस्य कटकं क्रियते, तत्र कुण्डलाकृतिम् उपमृद्य तत्र कटकाः क्रियन्ते। यस्मिन् समये कुण्डलानि क्रियन्ते तस्मिन् समये तत्र स्वर्णद्रव्यनिष्ठा तत्र कुण्डलत्व आकृतिः तत्र आविर्भूयते। यदा तस्य द्रव्यस्य कुण्डलस्य उपमर्दनं भवति तदा कुण्डलत्व जाति तदानीं तत्र तिरो भवति। अनन्तरं यदा कटकस्य निर्माणं जायते तदा कटकाकृतिः तत्र आविर्भवति। एवं द्रव्याश्रितत्वादेव जातेः आविर्भावः, जातेः तिरोभावः, द्रव्यस्य च नाशः, द्रव्यस्य च आरम्भः एवं भवति। अतएव अधिकरणगतिः साहचर्या इति भाष्यकारः कथयति। आकृतौ आरम्भणेन सम्भवः नास्ति इति कृत्वा आकृतिसहिचरिते द्रव्ये आरम्भणादीनि भविष्यन्ति इति भाष्यकारः समादधाति। अत्र पुनः प्रश्नः भवति, एकस्मिन्नेव क्षणे न च उत्पत्तिर्भवति न च विनाशः। तत्र क्रियाविषये ज्ञानविषये इत्थमुक्तं वर्तते, उत्पद्यते तिष्ठति नश्यति। क्रियापि उत्पद्यते, एकस्मिन् क्षणे उत्पद्यते, द्वितीये क्षणे तिष्ठति, तृतीये क्षणे नश्यति। तो ज्ञान, क्रिया, इच्छा एते सर्वेपि क्षणद्वयावस्थायिनः भवन्ति। अतएव भाष्यकारः कथयति न च एकम अनेकाधिकरणस्थं युगपत् आदित्यादिवद् विषया न खल्वपि एकम अनेकाधिकरण युगपत् उपलभ्यते इति आदित्यवद् विषयो भविष्यति। यद्यपि एकम तत्र स्वरूपम अनेकाधिकरणस्थम एक कालावच्छेदेन उपलब्धुं न शक्यते, तथापि आदित्यवत् तस्य विषयता भवति। यथा आकाशस्थः एकः एव आदित्यः एक कालावच्छेदेनैव भिन्नाधिकरणस्थैः जनैः प्राप्यते। एवं तथा एतस्यापि ज्ञानं भवति। एका एव आकृतिः भिन्न द्रव्यस्थः एक कालावच्छेदेन ज्ञातुं शक्यते। यथा पूर्वम् उदाहरणं यद् दत्तम् आसीत् कुण्डलस्य कृते, एका एव कुण्डलाकृतिः तद्द्रव्य विशिष्टा तत्र भिन्न भिन्न क्षेत्रे भिन्न भिन्न द्रव्ये सा जातिः कालावच्छेदेनैव द्रष्टुं शक्यते। यथा आकाशस्थः
एक एव आदित्यः भिन्नैः भिन्नैः भिन्नस्थले उपस्थितैः जनैः अवलोक्यते। एवं अत्रापि तथा बोलते तद्यथा एकः अधिकरण आदित्यः अनेकाधिकरणः युगपत् उपलभ्यते। अत्रापि कश्चन विचारः भवितुमर्हति। कः विचारः? तत्र एकः एव द्रष्टा एक कालावच्छेदेन भिन्नाधिकरणस्थः न भवितुमर्हति। एकस्मिन् काले एकत्रैव एकः जनः उपस्थातुमर्हति। तर्हि तत्र एकेन द्रष्ट्रा अनेकाधिकरणस्थमादित्यं युगपत् नोपलब्धुं शक्यते। तर्हि एतत् उदाहरणं कथं संभवम्? नैको द्रष्टा अनेकाधिकरणस्थम् आदित्यं युगपत् उपलभते। अर्थात एकः द्रष्टा एकत्रैव आदित्यं उपलभते। अन्यः कश्चन दृष्टः तत्र अन्यत्र आदित्यम् उपलभते। अपि च अन्यत्र बहुत्र स्थलेषु भिन्नाः एव द्रष्टारः भिन्नेषु युगपत् एककालावच्छेदेन आदित्यं तत्र द्रष्टुं शक्नुवन्ति। किन्तु एककालावच्छेदेन एकः एव द्रष्टा बहुत्र स्थितः न भवितुमर्हति। एकस्य एकत्रैव स्थितेः सत्त्वात्। अतः अत्र उदाहरणोदाहर्ययोः तत्र भेदः भवति। अतः एतद् उदाहरणं न भवितुं शक्नोति। यत् उदाहरणस्य तावत् किञ्चित् लक्षणं वर्तते। लौकिकपरीक्षकयोः यत्र दृष्टिसाम्यं तत् उदाहरणं कथ्यते। लौकिकः तत्र अध्येता, परीक्षकः तत्र आचार्यः, उभयोः तत्र एकस्वरूपं भवति। अर्थात् तत्र उदाहरणयोः समानविषयकत्वं यदा भवति तदैव उदाहरणत्वं तस्य भवितुमर्हति। अतः तु भिन्नविषयता वर्तते। अतः एतद् उदाहरणं न भवितुमर्हति। एवं तर्हि भाष्यकारः अपरम् उदाहरणं प्रयच्छति। इतीन्द्रवद्विषयः तद्यथा एकः इन्द्रः अनेकस्मिन् क्रतुशते आहूतः युगपत् सर्वत्र भवति एवं आकृति युगपत् सर्वत्र भवेदिति। यागे इन्द्रस्य आवाहनं भवति। यागकर्मणि एकः एव इन्द्रः विविधेषु स्थानेषु एकस्मिन् यागेपि तत्र आहूयते। एकत्र स्तम्भे आहूयते, नवग्रहमण्डले आहूयते। एवमेव तत्र सर्वतोभद्रमण्डलादिषु तत्र स्थाप्यते। तो यदा एकस्मिन् यागे एव बहुत्र इन्द्रः आहूयते तथैव विविधेषु यागेषु तस्यैव एकस्यैव इन्द्रस्य आवाहनं सर्वत्र भवति। एककालावच्छेदेन भवति। अतएव इन्द्रः अनेकस्मिन् क्रतुशते आहूतः युगपत् एक कालावच्छेदेन सर्वत्र भवति। आहूतः सर्वत्र भवति। एवं आकृतिः अपि युगपत् सर्वत्र भवति। भवेदिति अत्र संभावनायाः लिङ्ग् भवितुमर्हति। भवेत् इत्यस्य किं तात्पर्यं? यदा संभावना लिङ्ग् उच्यते तदा तो क्वचित् उपलभ्यते क्वचित् नोपलभ्यते इति भवितुमर्हति। संभावनायाम् अत्र भवेत् इति तत्र विध्यर्थे इति स्वरूपं स्थातव्यं। भवेत् अर्थात् अवश्यमेव भवति इत्यर्थः। यदा कुण्डलाकृतिः तत्र मथुरायां भवति, प्रयागेपि भवति, काश्याम् अपि भवति, अन्यत्र वा भवति, सर्वत्र एका एव कुण्डलाकृतिः सर्वत्र राजते तथैव।
एवमेव कटकाकृति तथैव भवति। सा आकृति एवं तत्र गवाकृति अश्वाकृति तत्र बहुषु विविधेषु स्थलेषु तत्र अश्वेषु गोषु अजासु वा सर्वत्र सा राजते इत्यर्थः। तो द्रव्य अपि च अविनाशो नाश्रितत्वात् द्रव्य विनाशे आकृतेः अविनाश यथा पूर्वस्माभिः उक्तमासीत् द्रव्यद्वारैव आकृतिः आविर्भूयते द्रव्यनाशे सति आकृतिः तिरोभूयते। तो द्रव्य विनाशे आकृतेः अविनाशः कुतः अनाश्रितत्वात् अनाश्रिता आकृतिर्द्रव्यम्। किं तात्पर्यम् एतस्य अनाश्रितत्वात्? यथा गुणाः वर्तन्ते गुणाः सर्वत्र द्रव्याधीनाः यथा शुक्लादयः गुणाः वर्तन्ते द्रव्यनाशे सति तस्य तन्निष्ठ शुक्लत्वस्य अपि नाशो भवति। किन्तु एवं भूता आकृतिः तत्र गुणाश्रिता न भवति सर्वत्र। अन्यत्रापि तस्य स्वरूपस्य सत्त्वात् अन्यत्रापि प्रत्ययाभिधानात् आकृतिः तत्र अनाश्रिता कथ्यते। तस्य द्रव्याश्रयत्वे प्रतीतिर्भवति किन्तु सा अनाश्रिता भवति। किमुच्यते अनाश्रितत्वादिति? यदि इदानीमेव उक्तम् अधिकरणगतिः साहचर्यादिति भवतः कथनं यत् तत्र विरोधाभावः तत्र विरोधः दृश्यते। एकत्रैव भगवान् कथितवान् यद् अधिकरणगतिः साहचर्यादिति अधुना उच्यते अनाश्रिता आकृतिः द्रव्यम्। किमुच्यते अनाश्रितः? यावत् इदानीमेव उच्यते अधिकरणगतिः साहचर्यादिति। एतस्मिन् विषये भाष्यकारः समः ददाति। अविनाशो नैकात्म्यात् द्रव्य विनाशे आकृतेः अविनाशः कुतः अनैकात्म्यत्वात्। अर्थात एकस्मिन् आत्मनि एव आकृतिर्नैव तिष्ठति। तात्पर्यं किम् एतस्य? एतस्य तात्पर्यं वर्तते अनादि संसारः। यदा अनादि संसारः एकस्याः व्यक्तेः नाशेपि तन्निष्ठः जातेर्नाशः न भवति। अन्यस्मिन् तत्र अन्यस्यां व्यक्तौ तस्य दर्शनात्। अतएव भाष्यकारः समाददाति द्रव्य विनाशे आकृतेः अविनाशः कुतः अनैकात्म्यत्वात्। अविद्यमाना एकः आत्मा आश्रयत्वेन यस्याः स अनेकात्मा तस्य भावः अनैकात्म्यम्। तस्मात् अनैकात्म्यत्वात् अर्थात एकः एव आश्रयः तस्य नास्ति। अनन्ताः आश्रयाः तस्य वर्तन्ते। अनेकात्मा आकृतेः द्रव्यस्य तद्यथा वृक्षस्थः अवतानः वृक्षे छिन्नेपि न विनश्यति। अर्थात यथा अत्र काचन लता भवति यथा द्राक्षालता एकस्मिन् वृक्षे तत्र आश्रित्य तिष्ठति। कदाचित् कश्चन एधोर्थी तत्र वृक्षं छिन्नति। तो वृक्षे छिन्नेपि तत्र अवतानः लता या वर्तते द्रक्ष्यादि लता तस्याः लतायाः विनाशः न भवति।
अर्थात अवतान रूपा स्थितिर्भवति आकृते। आकृति ही द्रव्यम आश्रयते किंतु द्रव्यात् भिन्ना भवति। द्रव्यात् तत्र अविनाभावेन तत्र द्रव्येन सारा भवति। यतो एकस्मिन् द्रव्ये चेत् स्यात् तर्हि द्रव्यान्तरे तस्य उपलब्धिर्न भवितुमर्हति। एवं अत्र समाधानं दत्तं। यथा वृक्षस्य उपरि द्राक्षादि लताः अवतानाः स्थिताः, वृक्ष विनाशं न तत्र तदनन्तरमेव तस्याः लतायाः अपि विनाशः भवति। एवं जातिः अपि स्थितिर्भवति। वैरूप्य विग्रहौ द्रव्य भेदात्, वैरूप विग्रहौ अपि द्रव्य भेदात् भविष्यतः। किं तात्पर्यम्? प्रतिद्रव्यं भिन्नं भिन्नं भवति, समान रूपम् अपि न भवति, विरूपं भवति। द्रव्याणां स्वगत तत्र यः भेदः सः भिन्ना भिन्न भवति। यथा एकः एव मनुष्यः सामान्येन तत्र भिन्नाकृतित्वेन लभ्यते, अतएव तस्य परिचयो भवति। अयं देवदत्तः, अयं यज्ञदत्तः, अयं विष्णुदत्तः इत्यादि रूपेण। यदा समान रूपता स्यात् तर्हि भेद व्यवहारः कथं भवितुमर्हति? तो द्रव्याणां स्वगत भेद प्रतिबद्धता वर्तते, तस्य वैरूप्यमपि वर्तते, तादृशः कश्चित् विग्रहोऽपि वर्तते। द्रव्यगत भेदोपचारात् एकस्यामपि आकृतौ तत्र समुच्चयस्य उपत्तिर्जायते, अतः विग्रहः अनयोः तत्र न विरुद्धते। क्वचित् तत्र तस्याः स्थितिः भिन्नत्वेन तस्य दर्शनम्। अत्र अपरोपि एकः तर्कः व्यर्थेषु सामान्यात् सिद्धम्। अत्र वि इति विभिन्नस्य वाचकः, व्यर्थेषु विभिन्नार्थेषु च सामान्यात् सिद्धम्। विभिन्नार्थेषु सामान्यात् सिद्धम्। सामान्य अर्थात् सामान्य रूपस्य स्थितेः सिद्धत्वात्। सर्वत्र अश्नुतो हि अक्षः पद्यते पादः निमीते इति माषः, तत्र क्रिया सामान्या सिद्धम्। यदा अक्ष शब्दः अनेकार्थकः, पाद शब्दः अनेकार्थकः, माष शब्दः अनेकार्थकः, किन्तु समेषामपि एतेषां शब्दानां या व्युत्पत्तिः सा एकैव। अश्नोति इति अक्षः, पद्यते इति पादः, निमेते इति माषः, तत्र क्रिया सामान्या सिद्धम्। क्रिया सामान्यात् अत्र यथा तत्र स्वरूप तत्र एतस्य किं तात्पर्यम् आगच्छति? तत् भिन्नासु क्रियासु तत्र अभिन्नत्वेन यः व्यवहारः भवति तदेव सामान्यत्वेन द्रव्यं वर्तते। यथा पाचकः इत्याश्रयान्तर्गतमपि सामान्यं तत्र संवेद सामान्यात् द्रव्ये तत्र भवति। यथा गैरिक धातु भवति, तद्गतं यत् लौहित्यं तत्र संयुक्त समवाय संबंधेन पटेपि तत् लौहित्यं प्रतीयते। अतः लोहितः पटः इति व्यवहारः जायते। यथा लोहितं गैरकम् इति प्रतीतिर्भवति। सामान्य रूपेण तथा प्रतीतिर्भवति। एवमेव यत् भिन्ना भिन्न आकृतिर्भवति प्रत्येकं जनानां, तथापि काचन एवं भूता एका आकृति सामान्येन सर्वत्र तिष्ठति। ताम् आकृतिं मत्वैव अयं मनुष्यः, अयं पशुः, अयं वृक्षः इत्यादि व्यवहारः जायते। तो सामान्येन किञ्चित् स्वरूपमादाय एव आकृतेः विचारः भवति। अपरोपि कश्चन विचारः भवति। अपरस्त्वाः पुराकल्प एतद् आसीत् षोडशमासाः कार्षापणम्, षोडशफलाश्च
माश संवट्यः एवमपि आसीत् व्यवहारः पुराकाले। अर्थात यदा एतेषां परिमाणवाची अर्थः गृह्यते तदा पुराकल्पे इति कथनं वर्तते। पुराकल्पे अर्थात सृष्टिकालादेव अयं व्यवहारः सम्प्राप्तः वर्तते। षोडशमासाः कार्षापणम्, षोडशमासाः कार्षापण परिमाणस्य भवति। षोडशफलाश्च तत्र मांसवटी परिमाणस्य भवति। तत्र संख्या सामान्यात् एवमेव सिद्धं भवति। अर्थात निःसामान्यं किमपि न तिष्ठति। फलतः या जातिः सा तत्र प्रतिव्यक्ति तिष्ठत्येव। यथा षोडशमासाः इति व्यवहारः भवति, तो मासत्वं प्रत्येकं मासे भवति, तो षोडशमासाः इति व्यवहारः जायते। एवं षोडशफला इति कथनेन फलत्वं प्रत्येकं भवति, तदेव षोडश इति संख्या तत्र जायते। तथैव अत्रापि यत्र द्वित्वं तत्रैव द्विवचनं, यत्र बहुत्वं तत्रैव बहुवचनं, यत्र एकत्वं तत्र एकवचनम्। आकृति पदार्थेपि तत्र आश्रयतया द्रव्यस्य प्रतीतेः सत्त्व तत्रापि स्वरूपाणामेशेषु विभक्तौ इति सूत्रस्य आवश्यकता भवति। यस्य व्यक्तिपदार्थकः अवच्छेदकतया तत्रापि जातेः आवश्यकता भवति। फलतः तत्रापि तत्र स्वरूपाणामेशेषु विभक्तौ इति सूत्रस्य आवश्यकता भवति। अनया रीत्या इति ज्ञायते यत् स्वरूपाणामेशेषु विभक्तौ इति सूत्रस्य जातिपक्षेऽपि आवश्यकता वर्तते, व्यक्तिपक्षेऽपि आवश्यकता वर्तते। फलतः एतस्य प्रत्याख्यानं संभवं नास्ति इत्येव अयं रीत्या स्वरूपाणामेशेषु विभक्तौ इति सूत्रस्य सम्पूर्णमपि भाष्यव्याख्यानं सम्पद्यते। अधुना तत्र भूयान् विचारः वर्तते प्रौढमनोरमायाम् एतस्मिन् सूत्रे, शेखरे च वर्तते। तत्र के नूतनाः विचाराः तत्र समागताः एतस्य विषये जिज्ञासा मन्ये तत्र भवतां भवितुमर्हति इति कृत्वा आगामिदिने पूर्वं प्रौढमनोरमास्थः यः विचारः एतस्मिन् सूत्रे वर्तते तस्य विषये वयं विचारं कुर्मः। अनन्तरं शेखरविषये विचारं कुर्मः। समयः सञ्जातः अद्य अधुनैव विरम्यते। सर्वान् प्रणम्य अस्तु।